ॐ गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं पञ्चमस्कन्धः अथ द्वादशोऽध्यायः। रघुगण उवाच। नमो नमः कारणविग्रहाय स्वरूपतुच्छीकृतविग्रहाय नमोऽवधूतद्विजबन्धुलिङ्ग निगूढनित्यानुभवाय तुभ्यं। ज्वरामयार्तस्य यथा गदं सत् निदागदग्धस्य यथा हिमाम्बः कुदेहमाना हि विदष्टदृष्टेः ब्रह्मन् वचस्ते अमृतम् औषधं मे। तस्माद्भवन्तं मम संशयार्थं प्रक्ष्यामि पश्चादधुना सुबोधम्। अध्यात्मयोगग्रथितं तवोक्तम् आख्यायि कौतूहलचेतसो मे। यदागयोगेश्वर दृश्यमानं क्रियाफलं तद्व्यवहारमूलं न यञ्जसा तत्त्वविमर्शनाय भवानमुष्मिन् भ्रमते मनो मे। ब्राह्मण उवाच। अयं जनो नाम चलन् पृथिव्यां यः पार्थिवः पार्थिवकस्य हेतोः तस्यापि चाङ्ग्र्योरधिगुल्पजङ्गा जानुर्मध्योरशिरोदरां सगाम् अंसेदिदार्वीशिबिका च यस्यां सौवीरराज्येत्यपदेशास्ति। यस्मिन् भवान् रूढनिजाभिमानो राजास्मि सिन्धुष्विति दुर्मदान्धः। शोच्यानि मां स्वम् अधिकष्टदीनान् विष्ट्या निगृह्णन् निरनुग्रहोऽसि। जनस्य गोप्तास्मि विकत्तमानो न शोभसे वृद्धसभासु दृष्टः। यदाक्षिताव्येव चराचरस्य विदामनिष्टां प्रभवं च नित्यं तन्नाम तोऽन्यद्व्यवहारमूलं निरूप्यतां सत्क्रिययानुमेयम्। एवं निरुक्तं क्षितिशब्दवृत्तम् असन्निधानात् परमाणवो ये अविद्यया मनसा कल्पितास्ति येषां समूहेन कृतो विशेषः। एवं कृशं स्थूलमनुर्बृहद्यद् असच्च सज्जीवमजीवमन्यते द्रव्यस्वभावाशयकालकर्म नाम्ना जयावेहि कृतं द्वितीयं। ज्ञानं विशुद्धं परमार्थम् एकम् अनन्तरं त्वबहिर्ब्रह्म सत्यं प्रत्यक् प्रशान्तं भगवच्छब्दसंज्ञं यद्वासुदेवं कवयो वदन्ति। रघुगणैस्तत्तपसा न याति न चेज्यया निर्वपनाद् गृहाद्वा न छन्दसा नैव जलाग्निसूर्यैः विना महत्पादरजोऽभिषेकम्। यत्रोत्तमश्लोकगुणानुवादः प्रस्तूयते ग्राम्यकथाविगातः निषेव्यमानोऽनुदिनं मुमुक्षोः मतिं सतिं यच्छति वासुदेवे। अहं पुरा भरतो नाम राजा विमुक्तदृष्टश्रुतसङ्गबन्धः आराधनं भगवत ईहमानो मृगो भवं मृगसङ्गाद्धतार्थः। स मां स्मृतिर्मृगदेहेऽपि वीर कृष्णार्चनप्रभवानो जगाति। अतो अहं जनसङ्घातसङ्गो विशङ्कमानो विवृतश्चरामि। तस्मान्नरो सङ्गसुसङ्गजात ज्ञानासिनेहैव विवृग्नमोहः। हरिं तदीहाकथनश्रुताभ्यां लब्धस्मृतिर्यात्यदि पारमध्वनः। ॐ इति श्रीमद्भागवते महापुराणे
पारमहंस्यां संहितायां पञ्चमस्कन्धे ब्राह्मणरघुगणसंवादे 12. गोपिका जीवनस्मरणं गोविन्द गोविन्द.